कण्डे काळि महाकाळि कालनीरदवर्णिनि काल कालखण्डात्मजाते श्री भद्रकाली नमोस्तुते दारुकादि महादुष्ट दानवखनिषूदने दीनरक्षणदक्षे श्री भ भद्रकाली नमोस्तु ते चराचर जगन्नाथे चन्द्रसूर्याग्निलोचने चामुण्डे चण्डमुण्डे श्री भद्रकाली नमोस्तु ते महैश्वर्यप्रदे देवी महात्रिपुरसुन्दरी महावीर्ये महेशी श्री भद्रकाली नमोस्तु ते सर्वव्याधिप्रशमनि सर्वमृत्युनिवारिणि सर्वमन्त्रस्वरूपे श्री भद्रकाली नमोस्तु ते पुरुषात्तप्रदे देवी पुण्यपुण्यबलप्रदे परब्रह्मस्वरूपे श्री भद्रकाणी नमोस्तु ते भद्रमूर्ते भगाराध्ये, भक्तसौभाग्यदायिके भवसङ्गणनाशे सङ्कटनाशे श्री भद्रकाणी नमोस्तु ते निस्तुले नित्ये निरपाये निरामये नित्यशुद्धे निर्मले श्री भद्रकाली नमोस्तु ते पञ्चमी पञ्च भूतेशी पञ्चाशल्पीठरूपे श्री भद्रकाली नमोस्तु ते चिन्मये सन्मये शिवे पद्मनाभाविवन्द्ये श्री भद्रकाली नमोस्तुते ते भद्रकाली पत्तु भक्त्या भद्रालये जपे जवम् ओदुर्कुं श्रविपूर्कुं प्राप्तमां श्री भद्रकाली नमः कण्डे कालि महाकाळि कालनीरदवर्णिनि काल कालखण्डात्मजाते श्री भद्रकाली नमोस्तुते दारुकादि महादुष्ट दानवखनिषूदने दीनरक्षणदक्षे श्री भद्रकाली नमोस्तु ते चराचर जगन्नाथे चन्द्रसूर्याग्निलोचने चामुण्डे चण्डमुण्डे श्री भद्रकाली नमोस्तु ते महैश्वर्यप्रदे देवी महात्रिपुरसुन्दरी महावीर्ये महेशी श्री भद्र भद्रकाली नमोस्तु ते सर्वव्याधिप्रशमनि सर्वमृत्युनिवारिणि सर्वमन्त्रस्वरूपे श्री भद्रकाली नमोस्तु ते पुरुषार्थप्रदे देवी पुण्या पुण्यबलप्रदे परब्रह्मस्वरूपे श्री भद्रकाली नमोस्तु ते भद्रमूर्ते भगाराध्ये भक्तसौभाग्यदायिके भव सङ्कटनाशे श्री भद्रकाली नमोऽस्तु ते निस्थूले निष्कळे नित्ये निरपाये निरामये नित्यशुद्धे निर्मले श्री भद्रकाली नमोस्तु ते पञ्चमी पञ्च भूतेशी पञ्चसङ्ख्योपचारिणि पञ्चाशल्पीठरूपे श्री भद्रकाली नमोस्तु ते कन्मषारण्यदावाग्ने चिन्मये सन्मये शिवे पद्मनाभाविवन्द्ये श्री भद्रकाली नमोस्तुते ते भद्रकाली पत्तु भक्त्या भद्रालये जपे जपम् ओदुवर्कुं श्रविपूर्कुं प्राप्तमां सर्वमङ्गलम् श्रीभद्रकाली नमः ण्डे कालि महाकाळि कालनीरदवर्मिनि कालखण्डात्मजाते श्री भद्रकाली नमोस्तुते दारुकादि महादुष्ट दानवखनिषूदने दीनरक्षणदक्षे श्री भद्रकाली नमोस्तु ते चराचर जगन्नाथे चन्द्रग्निलोचने चामुण्डे चण्डमुण्डे श्री भद्रकाली नमोऽस्तु ते देवी महात्रिपुरसुन्दरी महावीर्ये महेशी श्री भद्रकाली नमोस्तु ते सर्वव्याधिप्रशमनि सर्वमृत्युनिवारिणि सर्वमन्त्रस्वरूपे श्री भद्रकाली नमोस्तु ते पुरुषात्तप्रदे देवी पुण्या पुण्यबलप्रदे परब्रह्मस्वरूपे श्री भद्रकाली नमोस्तु ते भद्रमूर्ते भगाराध्ये भक्तसौभाग्यदायिके भव श्री भद्रकाली नमोस्तुते ते निस्थूले नित्ये निरपाये निरामये नित्यशुद्धे निर्मले श्री भद्रकाली नमोस्तु ते पञ्चमी पञ्च भूतेशी पञ्चसङ्ख्योपचारिणि पञ्चाशल्पीठरूपे श्री भद्रकाली नमोस्तुते ते कन्मषारण्यदावाग्ने चिन्मये सन्मये शिवे मनभाविवन्द्ये श्री भद्रकाली नमोस्तुते ते भद्रकाली पत्तु भक्त्या भद्रालये जपे जपम् ओदु ऊर्कुं श्रविपूर्कुं प्राप्तमां सर्वमङ्गलम् श्रीभद्रकाली नमः ण्डे काळि महाकाळि कालनीरदवर्मिनी काल कालखण्डात्मजाते श्री भद्रकाली नमोस्तुते दारुकादि महादुष्ट दानवनिषूदने दीनरक्षणदक्षे श्री भद्रकाली नमोस्तु ते चराचर जगन्नाथे चन्द्रसूर्याग्निलोचने चामुण्डे चण्डमुण्डे श्री भद्रकाली नमोऽस्तु ते महैश्वर्यप्रदे देवी महात्रिपुरसुन्दरी महावीर्ये महेशी श्री भद्रकाली नमोऽस्तु ते सर्वव्याधिप्रशमनि सर्वमृत्युनिवारिणि सर्वमन्त्रस्वरूपे श्री भद्रकाली नमोऽस्तु ते पुरुषार्थप्रदे देवी पुण्या पुण्यबलप्रदे परब्रह्मस्वरूपे श्री भद्रकाणी नमोस्तु ते भद्रमूर्ते भगाराध्ये भक्तसौभाग्यदायिके भव सङ्कटनाशे श्री भद्रकाणी नमोस्तु ते निस्तुले निष्कळे नित्ये निरपाये निरामये नित्यशुद्धे निर्मले श्री भद्रकाली नमोस्तु ते पञ्चमी पञ्च भूतेशी पञ्चसङ्ख्योपचारिणि पञ्चाशल्पीढरूपे श्री भद्रकाली नमोस्तु ते चिन्मये सन्मये शिवे पद्मनाभाविवन्द्ये श्री भद्रकाली नमोस्तुते ते भद्रकाली पत्तु भक्त्या भद्रालये जबे जपम् ओदु ऊर्कुं श्रविपूर्कुं प्राप्तमां सर्वमङ्गलम् श्रीभद्रकाली नमः कण्डे काळि महाकाळि कालनीरदवर्णिनि कालखण्डात्मजाते श्री भद्रकाली नमोस्तुते दारुकादि महादुष्ट दानवखनिषूदने दीनरक्षणदक्षे श्री भ भद्रकाली नमोस्तु ते चराचर जगन्नाथे चन्द्रग्निलोचने चामुण्डे चण्डमुण्डे श्री भद्रकाली नमोस्तु ते महैश्वर्यप्रदे देवी महातृपुरसुन्दरी महावीर्ये महेशी श्री भ भद्रकाली नमोस्तु ते सर्वव्याधिप्रशमनि सर्वमृत्युनिवारिणि सर्वमन्त्रस्वरूपे श्री भद्रकाली नमोस्तु ते पुरुषार्थप्रदे देवी पुण्या पुण्यबलप्रदे परब्रह्मस्वरूपे श्री भद्रकाणी नमोस्तु ते भद्रमूर्ते भगाराध्ये भक्तसौभाग्यदायिके भव श्री भद्रकाणी नमोस्तु ते निस्तुले निष्कळे नित्ये निरपाये निरामये नित्यशुद्धे निर्मले श्री भद्रकाली नमोस्तु ते पञ्चमी पञ्च भूतेशी पञ्चसङ्ख्योपचारिणि पञ्चाशल्पीठरूपे श्री भद्रकाली नमोस्तु ते कन्मषारण्यदावाग्ने चिन्मये सन्मये शिवे पद्मनाभाविवन्द्ये श्री भद्रकाली नमोस्तुते ते भद्रकाली पत्तु भक्त्या भद्रालये जपे जपम् ओदुर्कुं श्रविपोर्कुं प्राप्तमां सर्वमङ्गलम् श्रीभद्रकाली नमः